श्रीगणपतिस्तवं ब्रह्मविष्णुमहेशावूचुः अजं निर्विकल्पनिराकारमेकं निरानन्दमद्वैतमानन्दपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुणातीतमाद्यं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यं मुनुद्येयामाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं युगादिं गणेशं जगद्वापिनं विश्ववद्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। रजोयोगतो ब्रह्मरूपं श्रुतिज्ञं सदा कार्यसक्तं हृदाचिन्त्यरूपं जगत्कारकं सर्वविद्यानिदानं परब्रह्मरूपं गणेशं नताः स्मः। सदा सत्त्वयोगं मुदा क्रीडमानं सुरारीन् हरन्तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारं सदा विष्णुरूपं गणेशं नमामः। तमोयोगिनं रुद्ररूपं त्रिनेत्रं जगद्द्वारकं तारकं ज्ञानहेतुम् अनेकागमैः स्वं जनं बोधयन्तं सदा सर्वरूपं गणेशं नमामः। तमस्तोमहारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मरूपं परब्रह्मपारं मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः। निजैरोषधीस्तर्पयन्तं करोद्यैः सरोगान् कलाभिः सुधास्राविणीभिः दिनेशांशु सन्तापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः। प्रकाशस्वरूपं नभो वायुरूपं विकारादिहेतुं कलाकालभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदा शक्तिरूपं गणेशं नमामः। प्रधानस्वरूपं महत्तत्त्वरूपं धरावारिरूपं दिगेशादिरूपम् असत्सत्स्वरूपं जगद्वेतुभूतं सदा विश्वरूपं गणेशं नतास्तमः। त्वदीये मनः स्थापयेदङ्घ्रियुग्मे जनो विघ्नसङ्घ्नानपीडां लभेत। लसत्सूर्यबिम्बे विशाले स्थितोऽयं जनोद्वातं पीडां कथं वा लभेत। वयं भ्रामिताः सर्वथा ज्ञानयोगा तलब्धा तवाङ्घ्रि बहून् वर्षपूगान् इदानीमवाप्तास्तवैव प्रसादा प्रपन्नात् सदा पाहि विश्वम्भराद्य। गणेश उवाच इदं यः पठेत् प्रातरुत्थाय धीमान् त्रिसन्ध्यं सदा भक्तियुक्तो विशुद्धः सुपुत्रान् श्रियं सर्वकामान् लभेत परब्रह्मरूपो भवेदन्तकाले इति गणेशपुराणे उपासनाखण्डे त्रयोदशोऽध्याये श्रीगणपतिस्तवः।